ओम मुनित्रयं नमस्कृत्य उक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरुच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तस्त्रीलिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। अस्मिन् दशमे पाठे तत्र सर्वादौ तावत् वयम् अचिररितः इति सूत्रे कञ्चन विशिष्टं विचारं कृतवन्तः। नाम तत्र अचिररितः इति रत्वं यद् भवति तद् उत्वस्य नाम ऋतु उत इत्यनेन विधीयते यदुत्वं तस्य अपवादः कथं भवति इति तत्र आशङ्कितमादौ। नाम उत्वस्य इदं कथम् अपवादः भवति, यतोहि उत्वं यद् भवति तद् ङसिङसोः एव परतोः प्रवर्तते ऋतुः इत्यनेन। त्रिशब्दः चतुःशब्दश्च नित्यबहुवचनान्तः भवति। तस्मात् तु परतः एकवचनस्य ङस् इति प्रत्ययः एकवचनस्य च ङस् इति प्रत्ययः भवितुं नार्हति, अथवा एकवचनभूतः एकवचन संज्ञकः वा प्रत्ययः परतः भवितुं नार्हति चेत् तत्र उक्तं तथा न। तथापि भवति। कुतः? बहुव्रीहौ यत्र प्रियतिस्रः इत्यादीनि रूपाणि साध्यन्ते तत्र षष्ठी विभक्तेः एकवचने सप्तमी विभक्तेः च क्षन्तव्य पञ्चमी विभक्तेः एकवचने षष्ठी विभक्तेः च एकवचने प्रियतिस्रः इति रूपं साध्यते। तत्र उत्वं न स्यात्, तत्र ऋत्वमेव स्यात्। अतः तादृशप्रयोगेषु तत्र बहुव्रीहौ उत्वस्य बाधः स्यात्, ऋत्वमेव प्रवर्तेत। तदर्थम् अचिरऋतः इति उत्वस्यापि अपवादः भवति। तच्च अस्माभिः अग्रे तद्विषये पठिष्यते इति व्याख्यात्रापि तत्र उक्तं। ततश्च तत्र उक्तं यत् स्त्रियाम् इति त्रिचतुरोः एव विशेषणं भवति। त्रिचतुरोः स्त्रियां तिसृ तेन इह न मूले उक्तं त्रिचतुरोर्विशेषणान्नेह, अर्थात् प्रियास्त्रयः त्रीणि वा यस्याः सा प्रियत्रिः इति भवति इति तत्र अस्माभिः पठितं। तर्हि तत्र त्रि इति शब्दस्य स्थाने तिसृ इति आदेशः न भवति इति अस्माभिः तत्र पठितं। यतोहि अत्र विद्यमानः त्रिशब्दः यः अस्ति सः स्त्रीलिङ्गः नास्ति, सः एकत्र पुंलिङ्गः वर्तते, अपरत्र च नपुंसके वर्तते इति अस्माभिः तत्र पठितं। मतिशब्दवत् तत्र रूपाणि भवन्ति इति अपि तत्र दृष्टं। ततश्च तत्र आमि तु प्रियत्रयाणाम् इत्येव प्रयोगः भवति इति तत्र उक्तम्। अन्यानि चापि अत्र सर्वाणि रूपाणि अस्माभिः अत्र दृष्टानि। ततश्च प्रियाः तिस्रः यस्य सः इत्येवं रीत्यापि अस्माभिः अत्र बहुव्रीहौ विग्रहः कृतः प्रकारान्तरेण। तत्र त्रिशब्दः स्त्रीलिङ्गे भवति। अतः तत्र त्रिशब्दः स्त्रीलिङ्गे भवति इति कारणात् तत्र यः तावत् त्रि इति शब्दः भवति तस्य स्थाने तिसृ इति आदेशः भवत्येव। अतः तत्र प्रियतिसा इति रूपम् अस्माभिः साधितं। नाम तत्र ऋकारान्तत्वं तिसृ इति आदेशानन्तरं प्रियतिसृ इति शब्दस्य भवत्येव। अतः तत्र प्रियतिसा नाम अनङ् भवति, उपधः दीर्घः भवति इत्यादीनि कार्याणि यथा पूर्वं ऋकारान्तेषु शब्देषु अस्माभिः पठितानि तानि प्रवर्तन्ते एव इति। द्विवचने तत्र पूर्वसवर्णदीर्घं बाधित्वा रत्वमेव भवति अचिररितः इत्यनेन। यतः तदर्थम् अजादिविभक्तिः परतः अपेक्षिता भवति। अतः प्रियतिसृ औ प्रियतिस्रौ इति रूपं तत्र भवति। अपि च प्रियतिस्रः इति बहुवचने तत्र प्रथमाविभक्तेः बहुवचने जसि सति तत्र जसि परतः अस् भवति, अचिरऋतः इत्यनेन रत्वे सति प्रियतिस्रः इति रूपं बहुवचने सिद्धं भवति। एवं तर्हि पश्यन्तु, बहुव्रीहि समासः एव, परन्तु अन्यपदार्थप्रधानत्वात्
तत्र त्रिशब्दः क्वचित् पुल्लिङ्गत्वं प्राप्नोति, क्वचित् नपुंसकलिङ्गत्वं प्राप्नोति, क्वचित् स्त्रीलिङ्गत्वं प्राप्नोति। तिसृ इति आदेशस्तु तत्रैव यत्र स्त्रीलिङ्गत्वेन अयं तिसृ इति शब्दः व्यवह्रियमाणः भवति। यथा प्रियाः तिस्रः यस्य इत्येवं रीत्या विग्रहे कृते तु तत्र तिसृ इति आदेशः भवत्येव इति। तदिदम् अत्र नाम प्रसङ्गवशात् स्पष्टतार्थमिदम् अत्र उच्यमानं वर्तते। यद्यपि वयं तु तावत् तत्र अजन्तेषु ह्रस्व इकारान्तशब्दानां पठन्तः व्यवस्थां पठन्तः स्मः। समीचीनम् इति तत्र प्रियाः तिस्रः यस्य सः इत्यस्मिन् अर्थे प्रथमाविभक्तिः अस्माभिः तावता साधिता। प्रियतिसा, प्रियतिसौ, प्रियतिस्रौ, प्रियतिस्रः इति। तत्र सम्बोधने हे प्रियतिसः इत्येवं रूपं भवति। तदेव ऋतोङि सर्वनामस्थानयोः इत्यनेन तत्र गुणः भवति। ततश्च प्रियतिस्रस्, प्रियतिस् नैव गुणः न स्यात् खलु। मातः अथवा तत्र नाम पितः इत्यादिषु, पितः भ्रातः इत्यादिषु अस्माभिः सत्यं तत्र रत्वमेव भवति। सत्यं सत्यं। यतः सम्बोधनस्य तु सम्बुद्धिभिन्नः एव सर्वनामस्थानसंज्ञकः परतः अपेक्षितः। अत्र तु सम्बोधनं वर्तते। तर्हि सम्बोधने यद्यपि सु इति प्रत्ययः भवति, नैव गुणेन भाव्यं भोः। पश्यन्तु, सम्बुद्धिभिन्नः सर्वनामस्थानसंज्ञकः परतः अपेक्षितः इति नास्ति। सम्बोधने तद्वदेव यथा भ्रातः, पितः इत्यादीनि रूपाणि साधितानि। अत्र सम्बोधने गुणः भवति। का स्थितिः जायते? नाम ऋस्थाने अर् इति गुणः भवति। ऋतोङि सर्वनामस्थाने इत्यनेन। तर्हि हे प्रियतिस्रस्, नैव हे प्रियतिस् अर् स्, नाम सुप्रत्ययस्य सु इति अवशिष्यते। तस्य सुप्रत्ययस्य लोपः भवति, हल्ङ्यादिनलोपः भवति। हे प्रियतिसर् इति अवशिष्यते। रेफस्य विसर्गः भवति। हे प्रियतिसः इति प्रयोगः तत्र सिद्धः भवति। द्विवचने तु हे प्रियतिस्रौ इति पूर्ववदेव रूपं भवति। बहुवचने हे प्रियतिस्रः इति पूर्ववदेव तत्र रूपं भवति। समीचीनम्। ततः कथयति अग्रे। एतावान् विषयः, यद्यपि सम्बोधनं गतपाठे न पठितं, केवलं प्रथमा एव विभक्तिः गतपाठे विचारिता अस्माभिः। एतावान् विषयः अस्माभिः गते पाठे विचारितः। अयं च अस्माकं क्रमे तत्र दशमः पाठः सम्पन्नः। अधुना तावत् अजन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र 11 पाठः आरब्धः भवति। तत्र 11 अस्मिन् पाठे तदेव प्रियाः तिस्रः यस्य सः इत्यस्मिन् अर्थे प्रिय त्रि इति शब्दे, त्रिशब्दस्य स्थाने तिसृ इति आदेशानन्तरम् अस्माभिः यः शब्दः तत्र साधितः वर्तते तस्य शब्दस्य अत्र सिद्धिः कर्तव्या वर्तते। समीचीनं। तर्हि तत्र द्वितीयायाः विभक्तेः एकवचनस्य रूपं मूले दत्तमस्ति। व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति। प्रियतिस्रम् इति मूले पश्यन्तु, प्रियतिस्रम् इत्यादि। समीचीनं। तर्हि तत्र कथयति अमि पूर्वरूपं गुणं च बाधित्वा ऋत्वम् इति। नाम अत्र अमि परतः पूर्वरूपम्, अमि पूर्वः, गुणः केन ऋतोङि सर्वनामस्थानयोः इत्यनेन च यः गुणः भवति अजादिविभक्तौ परतः अनयोः द्वयोः अपि बाधं कृत्वा प्रकृते रत्वं नाम अचिरऋतः इत्यनेन रत्वं प्रवर्तते। अतः प्रियतिस्रम् इति रूपं प्रथमाविभक्तेः एकवचने भवति। कथयति अग्रे व्याख्याता गुणदीर्घोत्वानामपवादः इति पूर्वरूपस्य अपि उपलक्षणं। नाम पूर्वं यद्वचनम् उक्तं गुणदीर्घोत्वानाम् अपवादः।
समीचीनं। तद् पूर्वरूपस्यापि नाम तत्सदृशम् अन्यद् यत् कार्यं वर्तते पूर्वरूपाख्यं तस्यापि अयमपवादः भवति इति तस्य ज्ञापकं तस्यापि ज्ञापकम् इति नाम तस्यापि बाधकं रत्वं भवति इत्यस्यापि विषयस्य ज्ञापकं गुणदीर्घोत्वानामपवादः इति मूले यद्वाक्यम् उक्तं तद् भवति इति भावः। किमपि नास्ति नाम पूर्वरूपमपि प्रबाध्य रत्वं प्रवर्तते इति आशयः। मूले उक्तम् इत्यादि नाम इत्यादीनि रूपाणि तत्र बोध्यानि। तर्हि द्वितीया विभक्तेः द्विवचने प्रियतिस्रौ इति रूपं भवति। बहुवचने प्रियतिस्रः शस् भवति तस्य अस् भवति। अत्रापि अन्यान् सर्वान् विधीन् प्रबाध्य रत्वमेव प्रवर्तते। ऋवर्णस्य स्थाने र एव भवति। प्रियतिसर अस् प्रियतिस्रस् सस्य ऋत्वविसर्गे सति प्रियतिस्रः इति प्रयोगः तत्र सिद्धः भवति। समीचीनं। ततः तृतीयाविभक्तेः एकं रूपं यच्छति व्याख्याता प्रियतिस्रा। अत्रापि अजादिविभक्तिः परतः भवति। टा इत्यस्य आ अवशिष्यते। अतः प्रियतिसृ आ इत्यवस्थायां प्रियतिसृ इत्यत्र यः ऋवर्णः वर्तते तस्य स्थाने रेफः भवति। अतः प्रियतिसृ आ प्रियतिस्रा इति सिद्ध्यति। द्विवचने तु प्रियतिसृभ्यां बहुवचने च प्रियतिसृभिः इत्येवं रूपं भवति। मातृपितृ इत्यादिवदेव। चतुर्थीविभक्तेः एकवचनस्य रूपं यच्छन्नस्ति व्याख्याता प्रियतिस्रे। अत्रापि प्रियतिसृ इत्यस्मात् परतः ङे इत्यस्य ए इति अजादिविभक्तित्वेन वर्तते। अतः प्रियतिसृ इत्यत्र विद्यमानः यः ऋवर्णः वर्तते तस्य गुणः भवति। अतः प्रियतिसृ ए प्रियतिस्रे इति च रूपं तत्र सिद्धं भवति। समीचीनं। ततः तत्र द्विवचने नाम चतुर्थी द्विवचने प्रियतिसृभ्याम् इति पूर्वदेव भ्यसि सति तु प्रियतिसृभिः इति रूपं तत्र भवति। अधुना पञ्चमी विभक्तिः वर्तते। पञ्चमी विभक्तेः एकवचने षष्ठी विभक्तेः च एकवचने युगपद्व्याख्याता कथयन्नस्ति व्यवस्थां किं ङसि ङसोः प्रियतिस्रः इत्येव। तत्र प्रियतिसृ इत्यस्मात् ङस् भवति। आदौ ङसि भवति तदनन्तरं नाम षष्ठीविभक्तेः एकवचने ङस् भवति उभयोः अस् अवशिष्यते। प्रियतिसृ अस् इत्यवस्थायां तत्र ऋतु उतु इति उत्वं बाधित्वा ऋत्वं ऋतु उत इति यद् भवति तेन अत्र उत्वस्य बाधः क्रियते। उत्वस्य बाधं कृत्वा अत्र रत्वं प्रवर्तते। अतः प्रियतिसृ अस् प्रियतिस्रस् सस्य ऋत्वविसर्गे सति प्रियतिस्रः इति पञ्चम्यां षष्ठ्यां च एकवचने रूपं भवति। पञ्चमी द्विवचने तु तावत् प्रियतिसृभ्याम् इति भवति। पञ्चमी बहुवचने भ्यसि सति प्रियतिसृभ्यः इति च रूपं भवति। षष्ठी एकवचने प्रियतिस्रः इति साधितमेव। षष्ठी द्विवचने तत्र रूपं यच्छन्नस्ति व्याख्याता प्रियतिस्रोः अर्थात् प्रियतिसृ इत्यस्मात् ओस् इति प्रत्ययः परतः भवति। अजादिविभक्तिः सा इति कृत्वा अचिरऋतः इत्यनेन सूत्रेण तत्र रत्वं भवति। प्रियतिस् ऋ अस् प्रियतिस् ऋ ओस् प्रियतिस्रोस् सस्य ऋत्वविसर्गे सति प्रियतिस्रोः इति रूपं तत्र सिद्धं भवति। समीचीनम्। ततः षष्ठीविभक्तेः बहुवचने कथयन्नस्ति किं पश्यन्तु। आमि त्रयादेशं बाधित्वा परत्वात् तिस्रादेशे सति। नाम अत्र आमि परतः त्रयादेशं त्रय इति आदेशः न भवति त्रिशब्दस्य स्थाने। समीचीनं। तस्य बाधं कृत्वा परत्वात् तिस्रादेशः नाम परत्वात् तिस्रादेशे सति नाम तिस्रादेशः भवति केन त्रिचतुरोः स्त्रियां तिसृ तर्हि तिसृ इति भवति। आम् तिसृ आम् इति स्थिते कथयति रत्वं बाधित्वा नाम तिसृ इत्यत्र अचिरऋतः इत्यनेन रत्वस्य प्राप्तिः भवति परन्तु नुमचिरऋतुर्भावेभ्यो नुट्पूर्वविप्रतिषेधेन। अतः अत्र पूर्वं शास्त्रं यद् नुडुविधायकं वर्तते ह्रस्वनद्यापो नुटु तद् पूर्वविप्रतिषेधेन अत्र प्रवर्तते। नाम अचिरऋतः इति अत्र न प्रवर्तते इति भावः। एवं खलु। अतः प्रियतिसृणाम् अणत्वं भवति। प्रियतिसृणां नाम इत्यनेन दीर्घस्तु भवति यतोहि न तिसृ च तसृ इत्यनेन तत्र दीर्घस्य निषेधः उच्यते। अतः प्रियतिसृणाम् इत्येव तत्र प्रयोगः भवति इति भावः। समीचीनं।
सप्तमी विभक्तिः भवति, एकवचनं भवति, तत्रत्यं रूपं कथयन् अस्ति व्याख्याता प्रियतिस्री इति तत्र कथयति। नाम ऋतोङि इति गुणापवादः रत्वम्, अत्र तु ऋतोङि सर्वनामस्थानयोः इत्यनेन गुणः प्राप्तः आसीत्, परन्तु तं गुणमपि प्रबाध्य अत्र रत्वमेव भवति। नाम ऋ इति वर्णस्य स्थाने र इति भवति, अतः प्रियतिस् इ प्रियतिस्री इति रूपं तत्र सिद्धं भवति। द्विवचनस्य रूपं पुनः दत्तवान्। ओसि सति प्रियतिस्रोः यथा षष्ठी द्विवचने रूपं साधितं, तद्वत् अत्रापि प्रियतिस्रोः इति रूपं भवति। समीचीनं। ततः अग्रे बहुवचनस्य रूपं न दत्तवान्, तत्र सुप्रत्ययः भवति, प्रियतिसृ सु, तत्र आदेशप्रत्ययोः नैव सत्यम् आदेशप्रत्ययोः, यतः इणः परतः वर्तते एषः प्रत्ययावयवभूतः सकारः, अतः इणचकः ऋवर्णः, यतः इणि अन्तर्भवति। ततश्च अत्र विद्यमानः यः सु इति तस्य तत्र षत्वं भवति, अतः प्रियतिसृषु इति प्रयोगः तत्र सिद्धः भवति। समीचीनम्। इति प्रियाः तिस्रः यस्य सः प्रियतिसा अस्मिन् पक्षे प्रसङ्गवशात् रूपाणि दृष्टानि। समीचीनम्। अग्रे कथयति, व्याख्यातारं पश्यन्तु। ननु प्रियाः तिस्रः यस्य तत्कुलं प्रियत्री इति कथं? नाम तादृशं कुलं यस्य तिस्रः प्रियाः वर्तन्ते, कन्यकाः वा महिलाः वा अथवा यत्किमपि गावः वा, तिस्रः प्रियाः वर्तन्ते, तत्कुलं प्रियत्री इति भवति। तत् कथं सिद्ध्यति? नाम प्रयोगः तत्र प्रियत्री इति नपुंसकलिङ्गे प्रियत्री इति भवति, यथा दधि वारि इत्यादयः शब्दाः खलु, तद् प्रियत्री इति प्रयोगः तत्र भवति। तत् कथमिति कथयति। कुतः इति चेत् त्रिशब्दस्य स्त्रीलिङ्गत्वेन खलु, त्रिशब्दः यः वर्तते अत्र सः नाम विग्रहवेलायां स्त्रीलिङ्गे वर्तते। समग्रं पदं यद् वर्तते तत्तु अन्यपदार्थप्रधानत्वात् नपुंसकलिङ्गत्वं भजते, एवं खलु। परन्तु प्रकृते प्रियत्रीशब्दः इत्यस्मिन् समस्तपदे यः त्रि इति शब्दः वर्तते सः तु स्त्रीलिङ्गे एव खलु अस्माभिः लक्षितः, यतोहि प्रियाः तिस्रः यस्य कुलस्य तत्कुलं प्रियत्री इत्येवं रीत्या तत्र विग्रहः कृतः। तत् कथं सिद्ध्यति इति कथ्यते। तत्र अग्रे उक्तं, त्रिशब्दस्य स्त्रीलिङ्गत्वेन, त्रिशब्दः यः वर्तते तस्य तदेव कथयति, स्त्रीलिङ्गत्वेन तिस्रभावप्राप्तेः, नाम त्रिचतुरोः स्त्रियां तिसृ इत्यनेन सूत्रेण तिसृ इति आदेशः स्यात् तस्य स्थाने। इत्यत आह स्वमोर्लुकेति। नाम सत्यं भवता सम्यक् शङ्कितं, तथा न भवति। कुतः न भवति? तत्र प्रदर्श्यते, युक्तिः प्रदर्श्यते अथवा सिद्धान्तः प्रदर्श्यते। किमुच्यते? स्वमोर्लुकेति। मूले पश्यन्तु, स्वमोर्लुकालुप्तत्वेन, नाम सु अपि च अम् एतौ द्वौ यौ स्तः, तयोः लुकालुप्तत्वेन क्व तत्र निष्पन्नात् रूपात् परतः यः सुप्रत्ययः भवति अथवा अम् यः भवति तस्य स्वमोर्नपुंसकात् इत्यनेन लुक् क्रियते, एवं खलु। तदेव कथयन् अस्ति, लुकालुप्तत्वेन प्रत्ययलक्षणाभावान्न तिस्रादेशः इति। तदेव व्याख्याता कथयन् अस्ति, स्वमोर्नपुंसकात् इति स्वमोः, नाम सु इति प्रथमविभक्तेः एकवचनम्, अम् इति द्वितीयाविभक्तेः एकवचनं, तयोः लुकालुप्तत्वेन नलुमताङ्गस्य इति प्रत्ययलक्षणाभावात्, नाम लुकालुप्तत्वेन नलुमताङ्गस्य इत्यनेन प्रत्ययलक्षणत्वं न भवति, खलु। कथयति, विभक्तिपरकत्वाभावान्न तिसृभावः इत्यर्थः। समीचीनं। विभक्तिः तत्र प्रत्ययलक्षणत्वेन परतः उपस्थिता एव न भवति, उपस्थिता चेदपि अङ्गकार्यं न भवति, एवं खलु। प्रत्ययलोपे प्रत्ययलक्षणम् इत्युच्यते,
प्रत्यये लुप्ते तदाश्रितं कार्यं भवति, परन्तु न लुमताङ्गस्य नाम लुमता यदि लुप्तः कश्चन प्रत्ययः तर्हि तदाश्रितम् अङ्गकार्यं न भवति। अत्र प्रियत्रि इति अङ्गं वर्तते, तस्य तिसृ इति आदेशः न भवति। अर्थात् प्रत्ययलक्षणत्वेन अत्र अङ्गकार्यम् अथवा तिसृ नाम प्रत्ययलक्षणाभावेन प्रकृते तिसृ इति आदेशः एव न भवति इति भावः। कुतः? यतः त्रिचतुरोः स्त्रियां तिसृ चतुस्रि इत्यस्मै सूत्राय परतः विभक्तिः अपेक्षिता भवति। विभक्तिः इति तत्र निमित्तं भवति। एवं खलु प्रत्ययलक्षणाभावः नाम प्रत्ययलक्षणस्य अभावः नाम प्रकृते प्रत्ययलोपे प्रत्ययलक्षणम् अस्ति चेदपि अङ्गकार्यं न भवति। त्रिचतुरोः स्त्रियां तिसृ चतुस्रि इति अङ्गकार्यमस्ति एव खलु। तिसृ इति आदेशः अङ्गकार्यमेव वर्तते, अतः अङ्गकार्यं न भवति। यतोहि नलुमताङ्गस्य इत्यनेन किमुच्यते? नलुमताङ्गस्य इत्यनेन उच्यते लुमता लुप्ते सति तदाश्रितम् अङ्गकार्यं न भवति। नाम तत् प्रत्ययम् आश्रित्य यदङ्गकार्यं भवति तन्न भवति इति भावः। प्रकृते अङ्गकार्यमस्ति एव खलु। अतः प्रत्ययलक्षणस्य अभावः नाम तं लुप्तं प्रत्ययम् आश्रित्य यद् अङ्गकार्यं भवति तत् कार्यं न भवति इति। अन्यथा परन्तु यतोहि प्रत्ययस्तु प्रत्ययलक्षणं तु तत्र अस्ति एव, प्रत्ययलक्षणं नास्ति इति वक्तुं न शक्नुमः। अत्र किञ्चित् स्पष्टतार्थं वदन् अस्मि, भ्रमं मा प्राप्नुवन्तु। प्रत्ययस्तु तत्र अस्ति एव। कुतः? यथा सुबन्तत्वमपि सम्पादनीयं खलु प्रियत्रि इत्यस्य, यथा दधि इत्यस्य, अथवा तत्र वारि इत्यादीनां सुबन्तत्वं सम्पाद्यते। कथं? तत्रापि नपुंसकलिङ्गत्वमेव वर्तते खलु। नपुंसकलिङ्गात् परतः एव तत्रापि सु अपि च अम् इत्यनयोः लोपः भवति। तथापि तत्र तस्य पदत्वं सम्पादनीयं चेत् सः प्रत्ययः लुप्तः तत्र प्रत्ययलक्षणत्वेन तिष्ठत्येव, अतः एव तस्य सुबन्तत्वं सम्पद्यते किल। एवं किल। अत्र कः आशयः नाम ग्रन्थकारस्य प्रत्ययलक्षणाभावात् नाम लुमता लुप्ते सति यः प्रत्ययः तत्र प्रत्ययलक्षणत्वेन समागच्छति तदाश्रितम् अङ्गकार्यं न भवति इति। न लुमताङ्गस्य इत्यत्र अस्माभिः पठितम् एव वर्तते, न लुमता अङ्गस्य इति। समीचीनं। तथा चेत् तत्र तिसृ इति आदेशः एव न भवति इति भावः। सम्यक्। तदेव व्याख्यात्रापि उक्तं स्वमोर्नपुंसकात् इति स्वमोर्लुकालुप्तत्वेन नलुमताङ्गस्य इति प्रत्ययलक्षणाभावात् विभक्तिपरकत्वाभावान् न तिसृभावः इत्यर्थः। वस्तुतः विभक्तिपरकत्वं भवति, परन्तु तिसृ इति आदेशः अङ्गकार्यम् इति, अङ्गकार्यं न भवति इति अभिप्रायः वर्तते नलुमताङ्गस्य इत्यस्य, यच्च अस्माभिः पठितमेव। यथा प्रत्ययलक्षणत्वेन प्रत्ययः एव तत्र नागच्छेत् तर्हि पदत्वं कथम्? एवं वा न वा? अतः एवं रीत्या अत्र सङ्गतिः कर्तव्या। नाम लाघवेन अत्र नलुमताङ्गस्य इत्यस्य प्रवृत्तिः भवति इति लाघवेन उक्तवान् अस्ति ग्रन्थकारः। वस्तुतः आशयः अत्र एवम् अस्माभिः अवगन्तव्यः यत् प्रत्ययलक्षणे सति तदाश्रितम् अङ्गकार्यं न भवति। अङ्गकार्यं च किं? तिसृ इति आदेशः। प्रियत्रि इति अङ्गमपि वर्तते, किञ्चित् तिसृ इति आदेशः येन सूत्रेण क्रियते तत् सूत्रम् अङ्गाधिकारे पठितं वर्तते। अतः एषा तत्र स्पष्टता अस्माभिः स्थापनीया बुद्धौ। समीचीनं। ततः तत्र अग्रे किमुच्यते चेत् तदस्ति अस्माभिः अधुना द्रष्टव्यम्। अग्रे कथयति तर्हि प्रियत्रि इति रूपं सिद्धं भवति प्रथमाविभक्तेः एकवचने। समीचीनम्। इदानीम् अग्रे अत्र कश्चन विचारः। अत्र द्विविधानि रूपाणि भविष्यन्ति, परन्तु कथं तदग्रे वक्ष्यते। किं कथयति चेत् व्याख्याता तत्र इङ्गितं करोति अनित्यत्वादिति। समीचीनं। तत्र पश्यन्तु, मूले उक्तं किं? नलुमताङ्गस्य इति निषेधस्य अनित्यत्वात् पक्षे प्रियतिसृ।
एवं खलु नाम नलुमताङ्गस्य इति योऽयं निषेधः प्रत्ययलक्षणविषये अङ्गकार्य सम्बद्धः यः निषेधः उक्तः वर्तते सः अयं निषेधः तत्र अनित्यः वर्तते नाम क्वचित् प्रवर्तते क्वचित् न च प्रवर्तते समीचीनं तदेव कथयति व्याख्याता तत्र स्पष्टतां करोति नलुमताङ्गस्य इत्यस्य अनित्यत्वम् इकोज् विभक्तौ इत्यजग्रहणात् नाम इकोज् विभक्तौ इत्यस्मिन् सूत्रे अचग्रहणात् ज्ञायते यत् नलुमताङ्गस्य इति निषेधः अनित्यतां भजते परन्तु इति नपुंसकाधिकारे वक्ष्यते परन्तु तत् सद्यः वयं विस्तरेण न कथयिष्यामः तत् नपुंसकलिङ्गाधिकारे विस्तरेण वक्ष्यते अतः वयमपि तत्रैव चिन्तनं करिष्यामः सद्यः अत्र इदं मनसि भवतु यत् नलुमताङ्गस्य इति योऽयं निषेधः वर्तते सः निषेधः अनित्यः वर्तते नित्यः नास्ति क्वचित् प्रवर्तते क्वचित् न प्रवर्तते अथवा प्रयोगं दृष्ट्वा लक्ष्यं दृष्ट्वा प्रवर्तते तर्हि प्रियत्री नाम प्रियाः तिस्रः यस्य कुलस्य तत् कुलं प्रियत्री इत्येवमपि श्रूयमाणं वर्तते प्रियतृ अर्थात् ऋवर्णः अन्ते अस्ति चेत् तादृशत्वेन अपि सः तत् कुलं तत्र श्रूयमाणं वर्तते समीचीनम् अतः पक्षे नाम अनित्यताम् आश्रित्य तत्र नाम नलुमताङ्गस्य इत्यस्य अप्रवृत्त्या तत्र तिस्रादेशपक्षे अपि अत्र रूपाणि भवन्ति इति भावः तर्हि अजादिविभक्तिः एवं त्रिचतुरोः स्त्रियां तिसृ इत्यत्र तेन किमुक्तं विभक्तौ परतः इति एतावदेव खलु उक्तं तस्य एतावानेव अर्थः वर्तते स्त्रीलिङ्गयोः एतयोः आदेशौ स्तः विभक्तौ परतः समीचीनं तर्हि तत्र तदेव अग्रे कथयन्नस्ति अजादिविभक्तौ नपुंसकस्य झलचः इति नुमपेक्षया परत्वात् अचिरऋतः इति रत्वम् आशङ्क्याः रत्वादि इति मूले उक्तमस्ति खलु रत्वादिति मूले इदं क्व उक्तं रत्वात् पूर्वविप्रतिषेधेन नुं प्रियतिसृणी इति रूपं भवति तर्हि प्रथमाविभक्तेः एकवचने अत्र द्विविधं रूपम् अवगन्तव्यं प्रियतिस्रि क्षन्तव्यः प्रियत्रि इति एकं रूपं तस्मात् सुप्रत्ययः आगच्छति तस्य लोपः भवति प्रियत्रि इति सिद्धं भवति समीचीनं ततश्च अत्रैव तिस्रि इति नाम नलुमताङ्गस्य इत्यस्य अनित्यत्वात् प्रकृते तिस्रि इति नाम त्रि इत्यस्य स्थाने तिस्रि इति आदेशे सति प्रियतिसृ इत्यपि प्रयोगः तत्र सिद्धः भवति समीचीनम् अतः तत्र रूपद्वयं प्रथमाविभक्तेः एकवचने द्विवचने तु प्रियतिस्रीणि इति रूपं साधनीयं वर्तते तदेव व्याख्याता तत्र कथयति अजादिविभक्तौ नपुंसकस्य झलचः इति नुमपेक्षया परत्वात् अचिरऋतः इति रत्वम् आशङ्क्य आह नाम अचिरऋतः इत्यनेन रत्वं स्यात् इति आशङ्कां कृत्वा कथयति इति नाम अजादिविभक्तौ परतः रत्वं खलु विहितं वर्तते केन अचिरऋतः इत्यनेन एवं खलु तर्हि तदाशङ्क्य अत्र कथयति किं कथयति रत्वादिति मूले पश्यन्तु रत्वात् पूर्वविप्रतिषेधेन नुं प्रियतिसृणि इति भवति एवं खलु प्रियतिसृ औ इत्यवस्थायां प्रकृते पूर्वविप्रतिषेधेन नुमेव भवति इति भावः न नुमः प्रवृत्तिः अत्र भवति रत्वं न भवति तर्हि नुं केन नपुंसकस्य झलचः यतः तत्र नपुंसकस्य झलचः इति
नुमपेक्षया परत्वात् अचिररितः इति नाम वस्तुतः परत्वं कस्य वर्तते अचिररितः इति शास्त्रस्य परत्वं वर्तते पूर्वं शास्त्रं किं वर्तते नपुंसकस्य झलचः तत्र किमुक्तं नुमचिरत्रिज्वद्भावेभ्यः नुट् पूर्वविप्रतिषेधेन ओहो हा तत्तु नुटः प्रसङ्गः सत्यं सः विषयः नास्ति अत्र तु नपुंसकस्य झलचः अचिररितः इत्यनयोः द्वयोः मध्ये रत्वेन भाव्यं वा नपुंसकलिङ्गेन तत्र नपुंसकाश्रितं नत्वेन भाव्यं वा इति चेत् तत्र उच्यते यत् तत्र नुमा एव अत्र भूयते पूर्वविप्रतिषेधेन पूर्वविप्रतिषेधाश्रयणं प्रयोगानुसारमेव अत्रापि भवति इति भावः तर्हि प्रकृते नुम् एव भवति इति भावः तर्हि प्रियतिसृ न औ समीचीनम् औ इत्यस्य स्थाने शी इति आदेशः भवति एवं खलु नपुंसकाच्च इत्यनेन परतः औङः शी इति आदेशः भवति तर्हि प्रियतिसृ न ई प्रियतिसृणी णत्वं विधाय प्रियतिसृणी इति रूपं द्विवचने भवति तदिदम् अस्माभिः विस्तरेण नपुंसकलिङ्गप्रकरणे पठिष्यते परन्तु सद्यः प्रसङ्गानुरोधेन पुरतः प्रक्रिया आगता अस्ति उपस्थिता वर्तते अतः तस्याः प्रक्रियायाः निर्वाहः अत्र अस्माभिः कर्तव्यः एव समीचीनं ततः तत्र बहुवचने अपि नुं भवति प्रियतिसृ नुं नुमः न तत्र आगत्य तिष्ठति प्रियतिसृ न इ जस् आगच्छति तस्य स्थाने शि इति आदेशः भवति एवं खलु बहुवचने तत्र शि इति आदेशः भवति द्विवचने तु औङः औ इत्यस्य स्थाने शी इति आदेशः जातः परन्तु प्रकृते तु यः जस् वर्तते तस्य जस् इत्यस्य स्थाने शि इति आदेशः भवति जश्शसोः शिः एवं खलु तदेव सूत्रं किल तस्य तदपि सूत्रम् अस्माभिः अग्रेव पठिष्यते एवं खलु नपुंसकात् अङ्गात् उत्तरयोः जश्शसोः शि इति एवं रीत्या आदेशः भवति तर्हि शि इति आदेशः यदि जातः तर्हि का स्थितिः जायते इति चेत् प्रियतिसृ न इ प्रियतिसृणि णत्वं भवति प्रियतिसृणि इति भवति परन्तु अत्र ऋवर्णः यः वर्तते तस्य दीर्घः भवति समीचीनं तस्य स्थाने दीर्घः भविष्यति केन तत्र सर्वनामस्थाने च सम्बुद्धौ इत्यनेन नान्तस्य उपधायाः दीर्घः भवति नान्तमत्र नुमागमानन्तरमत्र नान्तत्वं भवति अतः ऋवर्णस्य दीर्घः भवति अतः प्रियतिसृणि इति रूपं भवति अस्तु व्याख्याता किं कथयन् अस्ति तत् पश्यामः इतः आरभ्य रत्वादिति रत्वात् पूर्वविप्रतिषेधेन नुं कथयति ल्यब्लोपे पञ्चमी ल्यब्लोपे पञ्चमी वक्तव्या इति कारकप्रकरणे अस्माभिः पठिष्यते अग्रे प्रासादात् पश्यति कोऽर्थः प्रासादम् आरुह्य पश्यति इति अर्थः तत्र भवति अर्थः तत्र आरुह्यति ल्यबन्तं पदं भवति अतः ल्यब्लोपे सति तत्र ल्यबन्तस्य लोपः तत्र भवति ल्यबन्तस्य लोपे सति तत्र पञ्चमीविभक्तेः विधानं भवति इति विस्तरेण अस्माभिः कारकप्रकरणे पठिष्यते तर्हि कथयति नाम रत्वात् पूर्वविप्रतिषेधेन इत्यत्र रत्वात् इति ल्यब्लोपपञ्चमी यदा आश्रीयते तर्हि अर्थः कथं तत्र कीदृशश्च ज्ञायते तत् कथयन् अस्ति पूर्वविप्रतिषेधेन रत्वं बाधित्वा नुमित्यर्थः नाम पूर्वविप्रतिषेधेन अत्र रत्वं बाधित्वा अत्रापि नुमेव भवति इति भावः समीचीनं तर्हि प्रकृते तत्र प्रियतिसृणि इति रूपं भवति नाम द्विवचनस्य प्रियतिसृणि इति व्याख्याता अधुना रूपं साधितं बहुवचने तु प्रियतिसृणि इति भवति व्याख्याता अग्रे कथयन् अस्ति रत्वं बाधित्वा नुमिणत्वं णत्वं च
स्पष्टमेव। प्रियतिसॄणि इत्यत्र कथयति जश्शसोः शिः। आम्, एषा प्रक्रिया मया पूर्वमुक्ता, व्याख्यातुः अनुसारम् अधुना तत्र प्रस्तूयमानं वर्तते। एवं किल, कथयति जश्शसोः शिः रत्वं बाधित्वा नुम्, नाम शस् स्थाने शि इति भवति, अतः तस्य नैव बहुवचने शस् नास्ति, जस् अस्ति, तस्य स्थाने शि इति भवति। तदनन्तरं रत्वं प्राप्तं भवति, परन्तु नुं भवति। प्रियतिसृ न इ प्रियतिसृणि कथयति शेः सर्वनामस्थानत्वात्, नाम शि इति सर्वनामस्थानसंज्ञां भजते। केन? शि सर्वनामस्थानं। तेन किं? तेन कथयति नान्तलक्षणदीर्घः, नाम अत्र सर्वनामस्थाने च सम्बुद्धौ इत्यनेन नान्तोपधायाः दीर्घः भवति, नाम ऋवर्णस्य दीर्घः भवति। प्रियतिसॄणि, तदनन्तरं तत्र णत्वं भवति, नकारादेशः भवति। प्रियतिसॄणि इति रूपं च तत्र सिद्धं भवति। समीचीनम्। एवं किल, तर्हि तत्र कथयति, अग्रे कथयन्नस्ति व्याख्याता, प्रत्ययोत्तरपदयोश्च इति सूत्रे प्रियतिसॄणि इति भाष्योदाहरणात् पूर्वविप्रतिषेधमाश्रित्य नुमारत्वबाधः इति बोध्यं, नाम नुमा अत्र रत्वबाधः भवति इति अस्माभिः अत्र बोध्यं। परन्तु एकः विषयः अस्ति खलु। कः विषयः? यत् तिसृ नलुमताङ्गस्य इत्यनेन तिसृ इति आदेशः विकल्पेन भवति इत्युक्तं खलु। तर्हि द्विवचने बहुवचने चापि अत्र रूपद्वयम् आगच्छेत् खलु, वा न वा? यथा एकवचने रूपद्वयम् अत्र भवति, प्रियत्रि अपि च प्रियतिसृ इति। यतः तत्र साक्षादेव उक्तं खलु, नलुमताङ्गस्य इति निषेधस्य अनित्यत्वपक्षे प्रियतिसृ, मूले पश्यन्तु, प्रियतिसृ इति रूपम्, अर्थात् प्रथमविभक्तेः एकवचने रूपद्वयं भवति, प्रियत्रि प्रियतिसृ। तर्हि द्विवचने अपि रूपद्वयं, त्रि इति यथा तिष्ठति तत्र प्रियत्रिणी इति, नाम इकारः अस्ति तत्र, प्रियत्रिणी। यस्मिन् पक्षे तिसृ इति आदेशः भवति तत्र तु प्रियतिसृणी, बहुवचने प्रियत्रीणि, तिसृ आदेशपक्षे प्रियतिसॄणि। एवं रीत्या तत्रापि रूपद्वयम् अत्र बोध्यं। समीचीनम्। अस्तु, व्याख्यातुः वचनं पुनः श्रोष्यामः, पुनः पश्यामः किं कथयति। प्रत्ययोत्तरपदयोश्च इति सूत्रे प्रियतिसॄणि इति भाष्योदाहरणात्, प्रियतिसृणी इति द्विवचनस्य, प्रियतिसॄणि इति बहुवचनेन भाष्योदाहरणं तत्र प्रदत्तं वर्तते। पूर्वविप्रतिषेधमाश्रित्य नुमारत्वबाधः इति बोध्यम्। आम्, तत्र जिज्ञासा जाता आसीत् खलु, नाम पूर्वविप्रतिषेधे अत्र मानं किम् इति चेत् भाष्योदाहरणमेव तत्र मानं भवति। मानं नाम प्रमाणं, भाष्योदाहरणमेव अत्र प्रमाणं रूपं भवति। अतः भाष्योदाहरणमेव पुरस्कृत्य अत्र वयं तत्र एवं रीत्या अत्र नुमं रत्वं प्रबाध्य नुमः एव प्रवृत्तिम् अत्र कुर्याम। अतः ऋवर्णः तथैव तिष्ठति इति भावः। समीचीनम्। अग्रे किं कथयति, मूले प्रथमाविभक्तिः साधिता। समीचीनं। द्वितीयाविभक्तिः कथं? द्वितीयाविभक्तिः अपि समाना एव, प्रियत्रि प्रियतिसृ इति एकवचनं, प्रियत्रिणी प्रियतिसृणी इति द्विवचनं, प्रियत्रीणि प्रियतिसॄणि इति बहुवचनं च द्वितीयाविभक्तेः भवति। सम्बोधने च कथं? सम्बोधने अत्र हे प्रियत्रे, वस्तुतः द्वितीयायाः पूर्वमेव सम्बोधनं वक्तव्यं। हे प्रियत्रे, हे प्रियतिसृ, सोर्लोपः भविष्यति। हे प्रियत्रिणी, हे प्रियत्रिणी, हे प्रियतृणी,
तिस्रादेशपक्षे एकं रूपं, तदभावे एकं रूपं। बहुवचने हे हे प्रियत्रीणि, हे प्रिय हे प्रियतिसॄणि एवं रीत्या बहुवचने अपि रूपद्वयं सम्बोधने अत्र अवगन्तव्यं। द्वितीया अस्माभिः उक्ता एव। तृतीयायां कः विशेषः तद् द्रष्टव्यम्। तत्र व्याख्याता कथयति, तृतीयादिषु वक्ष्यमाणपुंवदभावविकल्पपर्यायेण नुम्रभावौ इति। तत्र व्याख्याता तु साक्षात् कथयति प्रियतिसृण इति। मूले पङ्क्तिः या उक्ता तस्याः अर्थः स्पष्टः एव अस्ति। किमुक्तं पश्यन्तु, तृतीयादिषु नाम तृतीयाविभक्तेः आरभ्य वक्ष्यमाणपुंवदभावविकल्पात् नाम पुंवदभावस्य विकल्पः वक्ष्यते। केन? सूत्रमग्रे एकं पठिष्यते अस्माभिः। तृतीयादिषु भाषितपुंस्कं पुंवदगालवस्य इति सप्तमाध्यायस्य प्रथमपादस्य चतुस्सप्ततितमं सूत्रं भवति। नपुंसकलिङ्गे तत्र तृतीयादिषु नाम तृतीयाविभक्तितः आरभ्य तत्र विकल्पेन पुंवद्भावः भविष्यति। तर्हि प्रकृते अपि एकस्मिन् पक्षे तत्र स्त्रीलिङ्गत्वम् एव भवति, पक्षे तु तत्र क्षन्तव्यः, एकस्मिन् पक्षे तत्र नपुंसकलिङ्गत्वमेव भवति, पक्षे पुल्लिङ्गत्वं भवति। नपुंसकलिङ्गत्वं कथम् अत्र प्राप्तं वर्तते? यतोहि विग्रहवशात् प्रियाः तिस्रः यस्य तत्कुलम् इति खलु उक्तं वर्तते। अतः अपि च अजादिषु विभक्तिषु एव इत्यपि समर्थव्यं विकल्पेन पुंवदभावः। कोऽर्थः तस्य इति चेत् तृतीयादिषु विभक्तिषु अजादिषु भाषितपुंसकम् इगन्तं नपुंसकं गालवाचार्यस्य मतेन पुंवद भवति। नाम तन्नपुंसकलिङ्गे विद्यमानं प्रातिपदिकम् अथवा विद्यमानः शब्दः अजादिषु विभक्तिषु परतः, परन्तु तृतीयातः आरभ्य विकल्पेन पुंवदभावः भवति। अर्थात् इतः आरभ्य अजादिविभक्तौ परतः एकस्मिन् पक्षे तत्र पुंसी एव प्रियत्री शब्दः भवति, अपरस्मिन् पक्षे नपुंसके एव भवति, अपरस्मिन् पक्षे पुंसी च भवति इति सा व्यवस्था अग्रे वक्ष्यते। सम्यक्। अतः अत्र रूपवैविध्यम् इतोपि अत्र अस्माभिः द्रष्टुं लक्ष्यते। नाम एकस्मिन् पक्षे पुल्लिङ्गत्वं भवति, अतः कृत्वा नपुंसकलिङ्गमाश्रित्य यानि कार्याणि प्रवर्तन्ते तानि तत्र न प्रवर्त्स्यन्ति, नुमादीनि। तानि अधुना द्रक्ष्यामः। अत्र व्याख्याता कथयति प्रियतिसृण इति। मूले रूपं दत्तं खलु, प्रियतिसृण कथयति टायां पुंवत्वाभावपक्षे नुमि रूपं। नाम टा प्रत्ययः परतः भवति, पुंवदभावः यस्मिन् पक्षे न भवति तस्मिन् पक्षे इदं रूपं भवति इति भावः। सम्यक्। नाम नुमि सति इदं रूपं तत्र भवति इति। समीचीनं। तर्हि तत्र आम् नुं भवति, प्रियतिसृ न आ मेलनेन प्रियतिसृण इति रूपं सिद्धं भवति ऋकारान्तस्य। अग्रे प्रियतिस्रा कथयति पुंवत्वे नुम भावात् रत्वं। नाम पुंवत्वे तु नुं न भवति, सः नुम नाम नपुंसकलिङ्गाश्रितं नुं तदपि अग्रे वक्ष्यते, नपुंसकस्य झलचः इत्यादिकं। कथयति पुंवत्वे नुमभावाद् रत्वं। पुंवद्भावः यस्मिन् पक्षे भवति तस्मिन् पक्षे तु नुं न भवति, अतः रत्वमेव भवति। प्रियतिसृ यथा पित्रा इति साध्यते खलु, तद्वत् प्रकृते अपि प्रियतिस्रा इति रूपं तत्र सिद्धं भवति इति भावः। समीचीनं। ततः कथयति इत्यादीति। तर्हि तत्र इत्यादीनि रूपाणि नाम इति इमानि रूपाणि अत्र अवगन्तव्यानि, परन्तु अत्र तदपि बुद्धौ स्थापनीयं खलु। नपुंसकलिङ्गपक्षे तिस्रादेशविकल्पः अपि अस्ति खलु तदपि अत्र बुद्धौ स्थापनीयं।
अतः एकं रूपम् अन्यदपि अत्र भविष्यति। यथा वारिणा इति भवति तद्वत् प्रियत्रिणा इत्यपि खलु भवेत्। अपि च प्रियतिसृणा इति तिस्रादेशपक्षे पुंवद्भावः यस्मिन् पक्षे भवति तस्मिन् पक्षे तु तत्र नुम् न भवति तावदेव। अतः प्रियतिस्रा इति रूपं भवति इति भवेत् इति मम मतिः। द्विवचने रूपद्वयं प्रियत्रिभ्याम् इति एकं, तिस्रादेशपक्षे प्रियत्रिभ्यः। सम्यक्। द्विवचने बहुवचने च पुंवद्भावः नास्ति। कुतः? यतोहि अजादिविभक्तौ परतः एव तृतीयादिषु भाषितपुंसकं पुंवदगालवस्य इत्यनेन तत्र प्रयोगः उच्यते। इत्यनेन तत्र पुंवद्भावः उच्यते। पुंवद्भावः भवति चेदपि रूपव्यत्यासः नास्ति। प्रियतिसृभिः इत्येव रूपद्वयं तत्र भविष्यति। एवं खलु तिस्राभावपक्षे तु प्रियत्रिभ्यां प्रियत्रिभिः इति रूपं स्यात्। समीचीनम्। इत्यादि मूले उक्तम् इत्यादि। तर्हि इत्यादिना तत्र किं ग्राह्यं तद् अग्रे अधुना कथयन्नस्ति। एषः कः? व्याख्याता। कथयति प्रियतिस्रे, सम्यक्, प्रियतिसृणे इत्यादि बोध्यं। तर्हि तत्र चतुर्थी विभक्तेः एकवचने प्रियतिस्रे नाम सर्वादौ तु प्रियत्रि इत्येव शब्दः, तत्र तु प्रियत्रिणे इत्येव भवति इकारान्तः यत्र शब्दः। तिस्र इति आदेशः अपि भवति खलु नलुताङ्गस्य इत्यस्य अनित्यत्वात्। अतः तत्र प्रियतिसृणे इति प्रयोगः भवति। नपुंसकलिङ्गम् अस्ति, अतः कृत्वा नुमागमः तत्र भवति। समीचीनं। यदि तु तत्र पक्षे पुंवद्भावः वर्तते, यतः अजादिविभक्ति परतः वर्तते, तदा तु सामान्येन गुणः भवति। प्रियतिसृ ए प्रियतिस्रे इत्येव तत्र रूपं भवति। गुणः न रत्वम् इति वक्तव्यम्। अचिरऋतः इत्यनेन रत्वं भवति। प्रियतिस्रे इति रूपं तत्र भवति। समीचीनं। द्विवचने द्विविधं रूपं प्रियत्रिभ्यां प्रियतिसृभ्यां, बहुवचने प्रियत्रिभ्यः प्रियतिसृभ्यः इति रूपद्वयं। समीचीनम्। आगच्छन्तु अधुना पञ्चमीं प्रति। तत्र व्याख्याता किमपि न उच्यते, मूले अपि किमपि न उच्यते, परन्तु वयं तत्र रूपाणां सिद्धिं कुर्मः। पञ्चम्यां यत्र तु प्रियत्रि इति इकारान्तः शब्दः, तत्र तु प्रियत्रिणः इति प्रयोगः। पक्षे तत्र तिस्र इति आदेशः यत्र भवति तत्र प्रियतिस्रः इति प्रयोगः। समीचीनं। तत्र नुमः अवकाशः नास्ति खलु वस्तुनः। सत्यं। नपुंसकलिङ्गे तत्र नुम् अपि स्यादेव खलु। प्रियतिसृणः इति रूपं तत्र स्यात्। तर्हि प्रियतिसृन् अस् प्रियतिसृणस् णत्वादिकं विधाय प्रियतिसृणस् प्रियतिसृणः इति खलु प्रयोगः स्यात्। वा न वा इत्यपि अस्ति। अतः अत्रापि त्रैरूप्यम् अत्र अवगन्तव्यं। रपक्षे तु प्रियतिस्रः इति भवत्येव, न पुंवद्भावपक्षे। द्विवचने अजादिः विभक्तिः परतः वर्तते, अतः पुंवद्भावः भविष्यति। पक्षे च प्रियत्रि इत्येव अपि रूपं तत्र वर्तते। प्रियत्रि इत्येव यत्र वर्तते तत्र तु वस्तुनोः इतिवत् प्रियत्रिणोः, वारिणोः इतिवत् प्रियत्रिणोः इति रूपं स्यात्। तिस्र इति आदेशपक्षे प्रियतिसृणोः इति नपुंसकलिङ्गे नुमि सति प्रयोगः स्यात्। पुंवद्भावपक्षे तु तत्र रत्वे सति प्रियतिस्रोः इति आदेश इति प्रयोगः स्यात्। रूपत्रयं तत्रापि स्यात्। बहुवचने यत्र तु प्रियत्रि इत्येव शब्दः अस्ति, तत्र तु प्रियत्रीणां नोटिसति प्रियत्रीणाम् इति प्रयोगः तत्र स्यात्। एवं खलु। वारीणाम् इतिवत्। एवं खलु। पक्षे च तिस्रिति आदेशः भवति, तत्र प्रियतिसृणां न तिस्रचतुर्थितेन दीर्घस्य निषेधः वक्तव्यः इति इमानि रूपाणि अत्र च स्युः। समीचीनं। ततः सप्तमी विभक्तौ यत्र तु त्रि इति वर्तते, वारिणि इतिवत् प्रियत्रिणि इति स्यात्। तिस्रादेशपक्षे प्रियतिसृ इति स्यात्। ङि इति परतः रत्वं भवति, प्रियतिसृ इति स्यात्। यत्र तु नपुंसकलिङ्गत्वं वर्तते तत्र नुमि सति प्रियतिसृणि इति अपि स्यात्। समीचीनं। द्विवचने षष्ठी द्विवचनवत् रूपाणि
प्रियत्रिणोः प्रियतिसृणोः प्रियतिसरोः बहुवचने त्रि इति पक्षे प्रियत्रिषु तिसृ इति आदेशपक्षे प्रियतिसृषु इति रूपं स्यात् इति एवं रीत्या अत्र अन्यानि अपि सर्वाणि रूपाणि अस्माभिः यथायथं बोध्यानि अवगन्तव्यानि। समीचीनम्। इति कश्चन विशेषः प्रियतिसृ इति शब्दे अत्र अस्माभिः नपुंसकलिङ्गे पठितः। यद्यपि बह्व्यः व्यवस्थाः अङ्गीकुर्मः, बह्व्यः व्यवस्थाः अत्र नपुंसकलिङ्गसम्बद्धाः वर्तन्ते, ये तावता एतावता न श्रुताः वर्तन्ते, तथापि कश्चन प्राक्संस्कारः अस्माकं यदि अस्ति, नाम नपुंसकलिङ्गविषये काचित् प्रक्रिया पूर्वं श्रुता अस्ति यदि, अथवा अधुनापि यदि अवधानेन श्रुतं स्यात् यदि, तर्हि एते विचाराः पूर्णतया स्फुटाः भविष्यन्ति। विस्तरस्तु नपुंसकलिङ्गप्रकरणं पठित्वा इतोपि सूक्ष्मेण ज्ञातुं शक्यः। समीचीनम्। ततः तत्र अग्रे उच्यते द्वे रत्वे इति। नाम तदेव त्रिशब्दविषये यावान् विमर्शः तत्र आसीत् तावान् सर्वोऽपि कृतः, सम्पन्नताङ्गतः। अधुना इकारान्तस्त्रीलिङ्गेषु अधुना तत्र अग्रिमः शब्दः अत्र विचार्यमाणः वर्तते। यथा त्रि इति शब्दः इकारान्तस्त्रीलिङ्गः वर्तते, तद्वत् द्वि इति शब्दोऽपि इकारान्तस्त्रीलिङ्गशब्दः कश्चन भवति। सम्यक्। तदेव मूले उक्तं किं द्वे रे त्वे सत्याप् इत्युक्तम्। अपि च द्विशब्दः पुल्लिङ्गे अपि भवति, स्त्रीलिङ्गे अपि भवति, नपुंसकलिङ्गे अपि भवति इति वयं जानीमः। स्त्रीलिङ्गसन्दर्भः नाम स्त्रीलिङ्गप्रकरणमिदम्, अतः स्त्रीलिङ्गे एव तस्य विचारः अधुना अत्र क्रियमाणः वर्तते। समीचीनं। कथयति द्विशब्दात् विभक्तौ, एवं खलु, नित्यद्विवचनान्तः अयं शब्दः, अतः विभक्तौ सत्यां नाम विभक्तिः यदा परतः भवति तदा त्यदाद्यत्वे नाम त्यदादिनामः द्विपर्यन्तानामे वेष्टिः इति पूर्वं पठितं खलु। अतः द्वि इत्यत्र यः अन्ते इकारः वर्तते तस्य इकारस्य स्थाने अकारः भवति, द्व इति सिद्ध्यति। कथयति अजाद्यतष्टाप् इति टाप् इत्यर्थः। अजाद्यतष्टाप् इत्यनेन तत्र टाप् इति प्रत्ययो भवति इति भावः। अग्रे कथयति द्वे इत्यादि इति। मूले पश्यन्तु, द्वे कथयति टापि नाम द्व इत्यस्मात् शब्दात् टाप् इति भवति। द्व इति द्वि इत्यतः एव अत्वं विधाय सम्पन्नं वर्तते मूलशब्दस्वरूपं। तत्र द्वि इति आसीत्, तस्य अत्वानन्तरं द्व इति शब्दस्वरूपं सम्पन्नं वर्तते। समीचीनं। कथयति टापि सति तर्हि का स्थितिः जाता? द्व आ। कथयति सवर्णदीर्घे द्वाशब्दस्य, तर्हि सवर्णदीर्घे सति स्त्रीत्वविवक्षायां तत्र कः शब्दः अधुना सम्पन्नः? द्वा इति। द्वाशब्दस्य रमावद्रूपाणि इति भावः। एवं खलु। तर्हि द्वा इत्यस्मात् अनन्तरं तत्र औ इति प्रत्ययः भवति। अत्र द्विवचनस्य एव प्रत्ययः भवति, नान्यः इति अपि वयं जानीमः। द्वा औ इत्यवस्थायां तत्र तदेव औ आपः इत्यनेन औ इत्यस्य स्थाने शी इति आदेशः भवति। द्वा इ ततः गुणः भवति, आदुगुणः इत्यनेन गुणे सति द्वे इति रूपं तत्र सिद्धं भवति इत्यर्थः। समीचीनं। ततः कथयति मूले द्वे इति, अर्थात् द्वितीयायां विभक्तौ अपि द्वे इत्येव, एकवचनं बहुवचनं तु न भवत्येव। समीचीनं। तृतीयायां भ्यामि द्वाभ्यां तदेव द्वा इति तत्र अत्वं टापि च सति द्वा इति शब्दः सर्वत्र, मूलशब्दः स्त्रियाम् अत्र टाबन्तः एव अत्र अस्माभिः स्वीक्रियते द्वा इति। यद्यपि सर्वात्मना मूलतः तु द्वि इति भवति, परन्तु तस्य अत्वं तदनन्तरं टापि सति द्वा इति भवति। भ्यामि सति द्वाभ्यां, चतुर्थ्यां भ्यामि सति द्वाभ्यां, पञ्चम्यां भ्यामि परतः द्वाभ्यां, षष्ठ्यां द्वा ओस् इत्यवस्थायां तदेव आङि चापः इत्यनेन आङि ओसि च परतः इति उक्तं खलु।
तत्र एत्वं भवति। अतः अत्रापि आ इत्यस्य स्थाने ए भवति। द्वे ओस्, तदनन्तरम् अयादेशः भवति। द्वयोस् सस्य ऋत्वे विसर्गे सति द्वयोः इति रूपं सिद्धं भवति। सप्तमी द्विवचने अपि द्वयोः इति रूपं तत्र भवति। समीचीनम् इति द्विशब्दे कश्चन विशेषः अत्र उक्तः। अग्रे व्याख्यात्रा उक्तम् इति इदन्ताः, नाम इकारान्ताः शब्दाः एवञ्च अत्र सम्पन्नाः। मूले अपि उक्तम् इति इदन्ताः, नाम इकारान्ताः ह्रस्वेकारान्ताः शब्दाः अत्र सम्पन्नतां गताः इति। समीचीनं। ततः तत्र अग्रे वयं पश्यामः, ग्रहणकशास्त्रबलात् इकारग्रहणेन ईकारस्यापि ग्रहणं भवति। अतः ह्रस्व इकारान्तानां तु विवेचनं कृतं। तदनन्तरं वर्णक्रमः वर्तते दीर्घस्य ईकारस्य। अतः तदन्ताः शब्दाः अधुना अस्माभिः अग्रे अवलोकयिष्यन्ते। दीर्घेकारान्ताः शब्दाः स्त्रीलिङ्गे ये वर्तन्ते तेषु कः विशेषः वर्तते इति सः विशेषः इदानीम् अग्रे अस्माभिः ज्ञातव्यः वर्तते। कथयति व्याख्याता, अथ ईदन्ता निरूप्यन्ते, नाम ईकारान्ताः शब्दाः अधुना निरूप्यन्ते इति भावः। समीचीनं। कथयति, गौरीति, तत्र गौरी इति शब्दः तत्र दीर्घान्तः वर्तते, तस्य अन्ते दीर्घः ईकारः वर्तते। कथयति, गौरशब्दात्, अत्र मूलशब्दः भवति गौर। कथयति, गौरादिलक्षणञीषि षिद्गौरादिभ्यश्च इति भावः। तच्च सूत्रं षिद्गौरादिभ्यश्च इति स्त्रीलिङ्गप्रकरणे अस्माभिः पठिष्यते। सम्यक्। गौरादिलक्षणञीषि यस्येति च इति अकारलोपे, नाम यस्येति च इत्यनेन तत्र अकारस्य लोपः भवति। नाम गौर ई इत्यवस्थायां यस्येति इत्यनेन रेफात् परतः विद्यमानः यः अकारः तस्य लोपः भवति। गौर ई, गौरी इति शब्दः सिद्धः भवति। अग्रे कथयति, तस्मात् सुः, नाम गौरी इत्यस्मात् शब्दात् सुप्रत्ययः भवति। कथयति, हल्ङ्यादिलोपः इति भावः। हल्ङ्याभ्यो दीर्घात् सुवृत्तं हल् इत्यनेन सूत्रेण तत्र सोः लोपः भवति। अतः गौरी इत्येव तत्र प्रथमाविभक्तेः एकवचने भवति। समीचीनम् इति प्रथमाविभक्तेः एकवचनरूपं भवति। द्विवचने तत्र मूले गौर्यौ इति रूपं दत्तं। तत्र प्रक्रियां कथयति व्याख्याता, दीर्घाज्जसि च इति पूर्वसवर्णदीर्घनिषेधे यणिति भावः। सम्यक्। दीर्घाज्जसि च, दीर्घात् जसि इचि च परतः पूर्वपरयोः तत्र पूर्वसवर्णदीर्घः यः प्राप्तः भवति एकादेशत्वेन सः न भवति इति तस्य निषेधः जातः। निषेधात् परं तत्र यणे अवकाशः लब्धः। अतः यणि सति तत्र गौर्यौ, गौरी औ गौर्यौ इति रूपं भवति। समीचीनं। बहुवचनस्यापि मूले रूपं दत्तं गौर्यः। तत्रापि गौरी इत्यस्मात् जस् इति परतः भवति। तत्रापि पूर्वसवर्णदीर्घः प्राप्तः भवति, परन्तु तस्य तत्र बाधः भवति दीर्घाज्जसि च इत्यनेन। नैव, गौर्यः दीर्घाज्जसि च इति पूर्वसवर्ण गौर्यः इति दीर्घाज्जसि च इति पूर्वसवर्णदीर्घनिषेधे यणिति भावः। सत्यं, बहुवचने अपि दीर्घाज्जसि च एवं खलु। जसि इचि च यदि उच्यते तर्हि तु शसि परतः पूर्वसवर्णदीर्घः कथं निषिध्यते इत्येतस्मिन् विषये किञ्चिदत्र पठनीयम् अस्ति। नाम शसि परतः अपि भवति वा इति। तत्र निमित्तेषु किञ्चित् अहं भ्रमं प्राप्नुवन् अस्मि। दीर्घाज्जसि च एवं खलु, किमुच्यते, दीर्घात् जसि इचि च परतः, दीर्घाज्जसि इचि च परतः पूर्वसवर्णदीर्घो न स्यात्। समीचीनं। तथा चेत् तर्हि तु दीर्घात्
जसि इचि इच् बहुवचने परतः नास्ति खलु, तर्हि तत्र यण कथम् इति जिज्ञासा न जायते वा? ओ क्षन्तव्यः, अहमेव भ्रान्तः। शसः तु चर्चा नास्ति भोः, चर्चा तु प्रथमाविभक्तेः बहुवचनस्य चर्चा वर्तते। जस् एव परतः वर्तते। शसि तु भिन्ना व्यवस्था, तत्र तु गौरीः, तत्र तु पूर्वसवर्णदीर्घः भविष्यत्येव। अस्तु, तर्हि गौर्यः इति रूपं सिद्ध्यति। गौरी गौर्यौ गौर्यः इति सिद्ध्यति। सम्यक् सम्यक्, नाम पूर्वसवर्णदीर्घस्य निषेधः भवत्येव। नायं शस् परतः, अपि तु जस्। तर्हि गौर्यः इति रूपं सिद्धं भवति। एतावान् विशेषः गौरीशब्दविषये अद्य पठितः। अन्ये अग्रे अत्र इतोपि विशेषः पठिष्यते, तद् अग्रिमपाठे द्रक्ष्यामः। अद्यतनपाठे तु तावत् एतावन्तमेव भागं पठित्वा अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अस्माकं क्रमे अजन्तस्त्रीलिङ्गप्रकरणस्यास्य तत्र 11 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।